त्वं साक्षादात्मासि नित्यं वरदं वच्मि सत्यं वच्मि अवत्वं माम् अपवक्तारम् अपश्रोतारम् अपदातारम् अवधातारम् अवानोचानमवशिष्यम् अपपश्चात्ताद् अपपुरस्ताद् अवोत्तरात्ताद् अवदक्षिणात्ताद् अवजोर्ध्वात्ताद् अवाधरात्ताद् सर्वतो मां पाहि पाहि समन्ताद् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि पाःपदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूतारपरधरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तपमनुस्वरूपम् गकारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्त्यरूपम् बिन्दुरुत्तररूपम् नादस्सन्धानम् सकंहिता सन्धिः सैषा गणेश विद्या गणकर्षिः निजुर्गायकम्पनम् देवम् जगत्कारणमच्युतम् आविर्भूतम् चतुष्ट्यादो प्रकृते पुरुषात्परम् एवम् ध्यायति यो नित्यम् स योगी योगिनाम् वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तु लम्बोदराय एकदन्ताय विघ्नविनाशने शिवसदाय श्रीवरदमूर्तये नमो नमः ओम् भद्रम् कर्णे विष्णु